अष्टादशोऽध्यायः। श्रीभगवानुवाच वर्धमानमध्यशाखा अस्वस्थं प्राहुरव्यया छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्च चाहं प्रसृतास्तस्य शाखा गुणप्रविद्धा विषयप्रबाला अधश्च मूलानि सर्वदानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततो लभ्यते नानो न चादैक च सम्प्रतिष्ठा अश्वत्थमेनं सविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गतानि विवस्ति भूयः त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ते प्रसुता पुराणे निर्माण मोहाजित संगतोषा आध्यात्मनित्या विरतिकामः द्वन्द्वैर्विमुक्ता सुख दुःख संगे गच्छन्ति